भगवद्गीता। श्रीमद्भगवद्गीता। अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। यथा प्रकाशयत्येकः। यथा प्रकाशयत्येकः। कृत्स्नं लोकमिमं रविः। कृत्स्नं लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं। क्षेत्रं क्षेत्री तथा कृत्स्नं। प्रकाशयति भारत। प्रकाशयति भारत। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः।